शनिप्रदोषविशेष स्तोत्र नमा कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय रुतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलघात्राय स्थूलरोने तवै नमः नमो दीर्घाय शुष्काय कालदंष्टनमो स्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करीभयदाय च अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निःसृशाय नमोऽस्तु ते तपसादग्ध्वदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु कैश्यपात्मजसु नभे तु दुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरो त्वया विलोकिताः सर्वे नाशं यान्ति प्रसाद कुरु मे सौरे वारदो भवभास्करे एवंस्तुतः सदा ग्रहराजो महाबलः